श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्त महादेशिकाय नमः श्रीमते श्रीरंगरामानुज महादेशिकाय नमः श्रीमते श्रीवराह महादेशिकाय नमः अस्मद्गुरुपरम्परायै नमः श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरंगराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणशरणं प्रपद्ये। नमस्ते भाई, शुभकृत वर्षीय तिरुपावै उपन्यासस्य तिरुपावै उपन्यासे अद्यतन पद्यं भवति मुप्पत्तु मूवरिति विंशतितम पद्यं। कुत्तु विळक्करिय इति पूर्वतन पद्यस्य अर्थं वयं श्रुतवन्तः। तस्मिन् नपिने देवीम् उद्दिश्य, नीलादेव्याः अवतारभूतां नपिने देवीम् उद्दिश्य तत्त्वमन्ड्रु तगव इति किञ्चित् कोपेन कथितं स्यात्, अथवा नपिन्ना कुपिता स्यात्। यत् त्वया क्रियते तन्न साधु इति उक्तिं श्रुत्वा नपिन्ने तावत् कुपिता स्यात् इति मन्यन्ते गोपकन्याः गोदादयः गोदाद्याः। प्रथमं अनेन विंशतितमेन पद्येन प्रथमं कृष्णमेव उद्बोधयन्ति, तस्य पराक्रमत्वं स्तुत्य संस्तुत्य कृष्णम् उद्बोधयन्ति। कृष्णमपि कृष्णः अपि नागच्छति नापि नपिन्ने, अत एव एवं मन्यन्ते प्रायेण नपिन्ने कुपिता स्यात्। अस्माभिः एवम् उच्यमाना सा ईषत् कुपिता स्यात् इति, अतः पुनः नपिने देवीम् उत्तरार्धे नपिने देवीम् उद्बोधयन्ति स्तुवन्ति च। चतुर्थपञ्चकस्य अन्तिमपद्यम् एतत् मुप्पत्तुमुवरति। एतदनन्तरं कृष्णमेव उद्बोधयन्ति एकविंशतितम एवं द्वाविंशतितमपद्याभ्याम्। अनन्तरं कथं वा कृष्णेन आगन्तव्यम् इति त्रयोविंशतिपद्येन प्रार्थयित्वा अनन्तरं तस्य स्तवनं स्तुतिः भवति। तदनन्तरम् अन्तिमपञ्चकेन व्रतस्य समापनं, व्रतस्य फलयाचनम् इत्येवं रीत्या पद्यानि भवन्ति। इदानीं पद्यं श्राव्यते। पत्तु मूवर् अमरर्क मुन् सेन्று कप्पं तविर्कुं कलिये तुविलयाय् सेप्पमुडयाय् तिरलुडयाय् सेत्रार्क वेप्पं कोडुक्कुं विमला तुविलयाय् सेप्पेन्न मेन्मुलै सेव्वाय् चिरुमरुंगुल् नप्पिन्ने नंगाय् तिरुवे तुविलयाय् உக்கமும் தட்டொழியும் தந்துன் மணாளனை இப்போதே எம்மை நீராட்டேலோரும்பாவாய். முப்பத்து மூவர் அமரர்க்கு முன் சென்று கப்பம் தவிர்க்கும் கலியே துயிலையாய் செப்பமுடையாய் திரளுடையாய் செற்றார்க்கு வெப்பம் கொடுக்கும் விமலா துயிலையாய் செப்பென்ன மென்முலை செவ்வாய் சிறுமருங்குல் நப்பின்ன நங்காய் திருவே துயிலையாய் உக்கமும் தட்டொழியும் தந்துன் மணாலனை இப்போதே எம்மை நீராட்டேலோ ரொம்பாவாய்.
भगवतः कृष्णस्य पराक्रमत्वं स्तुयते मुप्पत्तु मूवर् अमरर्क्कु मुन् सेन्रु. त्रयस्त्रिंशत् देवाः सन्ति, तेषां कोट्यः विद्यन्ते, त्रयस्त्रिंशत् कोटिषु अथवा कोट्यः देवाः वर्तन्ते इति कश्चन पक्षः, अथवा त्रयस्त्रिंशत् गणेषु देवाः वर्तन्ते इत्यपि कैश्चित् गण्यते. अष्टबसवः, अष्टबसवः अष्ट, एकादश रुद्राः, द्वादश आदित्याः, अश्विनीकुमारौ द्वौ आहत्य त्रयस्त्रिंशत् इति गणना वर्तते. अथवा अश्विनी कुमारयोः स्थाने इन्द्रः प्रजापतिरपि कैश्चित् गण्येते. तादृशानां देवानाम् अमरर्क् अमरा निर्जरा देवाः इति हि अमरकोशः. अमराः यस्य मृत्युर्न विन्दते इति, किन्तु ते न मुक्ताः, मुक्तास्तु मोक्षस्य कृते भगवती श्रीमन्नारायणे उपायमेकम् अनुष्ठीय तस्य प्रीतिं सम्पाद्य तेन दत्तं मुक्तेन प्रदत्तं मोक्षं प्राप्नुवन्ति. मनुष्येभ्यः अधिकवर्षपर्यन्तं देवाः जीवन्ति. भूलोकात् देवलोके आयुः अधिकतया वर्तते देवानाम्. अस्माकं षण्मासः तेषां दिवा, अनन्तरं षण्मासः तेषां निशा इति. अस्माकं वर्षः एकः, तेषां दिनम् इतिवत् गण्यते. अत एव अमरर् इत्युच्यते, किन्तु तेषामपि प्रलयः भवत्येव, देवत्वं तावत् जायते, देवत्वं तावत् नश्यति. पुनः तेषां कर्मानुसारं ते पुनर्जन्म प्राप्नुवन्ति. तथापि अमरर् इति हि अमर्त्याः इति हि ते स्तूयन्ते. अमरर्क् मुन् सेन्रु यदा तेषां हानिः भवति, क्लेशः भवति, दुःखं भवति, तत्पूर्वमेव भगवान् तत् शमीकर्तुं, तत् दूरीकर्तुम् उद्युक्तः अस्ति. श्रीमद् रामायणे अपि रावणस्य वधं प्रति यदा देवाः याचितवन्तः, तथैव भगवान् सिद्धः आसीत् कस्य वा गृहे मया भवितव्यम् इति सः चिन्तयन् आसीत्. मुन् सेन्रु कप्पं तविर्कं कलिये तुयिलयाय. कप्पं कम्पः, संस्कृतभाषायां कम्पः नडुक्कम् इति उच्यते द्राविडभाषायां, तदेव कप्पम् इति अभवत्. कप्पं तविर्कं कलिये तञ्च कम्पं निवारणशीलः. कलि महाबलि इति वक्तुं शक्यते, बलवान् इति तुयिलयाय.
तुरयाय निद्रां त्यज उत्तिष्ठ इति अस्मिन् संदर्भे गजेन्द्र रक्षणमेव स्मर्यते आचार्यैः यथा गजेन्द्रः ग्रहेण पीडितः आसीत् नक्रेण पीडितः आसीत् नक्र गजेन्द्रयोः करिन्द्रयोः युद्धं जातम् अनन्तरं भगवान् यदा करिन्द्रः आदिमूल इति क्रोशनं कृतवान् तदा भगवान् झटिति तस्य गरुडवाहनेन आगत्य तं च रक्षितवान् गजेन्द्ररक्षात् त्वरितं भवन्तम् इति स्तुवन्ति वेदान्तदेशिकाः वेदान्ताचार्याः तस्मै त्वराय नमः इति पराशरभट्टार्याः स्तुवन्ति भगवान् हे भगवन् तव त्वरायै नमः यया त्वरया तुम् आगतवान् करिन्द्रं रक्षितुं तस्यै त्वरायै नमः इति अस्ति कश्चन किञ्चन पद्यं प्रातस्मरणाय नक्राक्रान्ते करीन्द्रे मुकुलितनयने मूलमूलेति खिन्ने नाहं न चाहं न च भवति पुनस्तादृशो मादृशेषु इत्येवं त्यक्तहस्ते सपदि सुरगणे भावशून्ये समस्ते मूलं यत् प्रादुरासीत् सदिशतु भगवान् मङ्गलं सन्ततं नः बहु अद्भुतं पद्यम् एतत् नक्राक्रान्ते करीन्द्रे मुकुलितनयने मूलमूलेति खिन्ने आदिमूल द्राविडभाषायाम् आदिमूलमे स्तुवन्ति आळ्वार् महाभागाः गजेन्द्ररक्षितारं भगवन्तं बहुत्र यदा करीन्द्रः मूल इति खिन्नः सन् आक्रोशनं कृतवान् देवाः सर्वेपि नाहं आदिमूलः स तु भगवान् एव इति तस्य साहाय्यं कर्तुं नैव गतवन्तः तर्हि भगवान् तस्य गरुडवाहनम् आरुह्य धावितवान् इति तत्रापि स्वारस्यं वदन्ति भट्टार्याः पराशरभट्टार्याः गरुडस्य वेगः तावत् मन्दः आसीत् इति अमन्यत भगवान् गरुडात् पुरतः धावित्वा स गरुडमपि आत्मना सह नीतवान् इति तेषां स्तुतिः तद्वत् मुपत्तुमुरमर्कमुञ्चन्द्र कप्पं तवेर्कं कलिये तुलयाय तदर्थमेव भगवान् योगनिद्रां कुर्वन् अस्ति शयनं कुतः तस्य सर्वजगत् स्रष्टुः शयनं कथं भवितुमर्हति प्रसूता माता शिशोः पार्श्वे भवने शयनं कर्तुं शक्नोति वा तुलयाय इदानीं कृष्ण त्वं गृहस्य अन्ते शयनं कुर्वन् अस्ति अभिनयं करोषि यथा त्वं देवानां कृते साहाय्यं कृतवान् इदानीम् अस्माकं कृते साहाय्यं करोतु किन्तु अस्माकं तु इदानीं दुःखम् इति किञ्चित् न किन्तु आशा वर्तते त्वाम् अनुभवितुं
इच्छा वर्तते त्वाम अनुभवितुम त्वया सह भवितुम तव शोभन मूर्तिम आकारं द्रष्टुम आशा वर्तते अस्माकं तावदेव अस्माकं कृते साहाय्यं त्वया कर्तव्यम् इति अतः उत्तिष्ठ सेप्पमुडयाय सेप्पम इत्युक्ते आर्जवम् न किमपि कपटत्वं न विद्यते किन्तु आर्जवं रक्षणे यदा प्रवृत्तः त्वं आर्जवेन खलु आचरति त्वं किम् उक्तवान् अस्माकं कृते श्वः आगच्छन्तु आगच्छत अहं युष्माकं कृते दर्शनं प्रदाय यत्किमपि याचितं तद्दास्यामि इति उक्तवान् सेप्पमुडयाय अतः उत्तिष्ठ तिरलुडयाय तव सदृशः न कोऽपि विद्यते त्वत्सदृशः न कोऽपि विद्यते वीर्यवान् पराक्रमवान् पराक्रमशाली न कोऽपि विद्यते सेट्रार्क् वेप्पं कोडुक्कुं विमला तुलयाय सेट्रार् वैरिणः वैरिणः न सोढुं शक्नुवन्ति भगवतः पराक्रमं तेजः सोढुं न शक्नुवन्ति सेट्रार्क् वेप्पं कोडुक्कुं विमला अनघ विमला इत्युक्ते अनघ अमलन आदिपिरान अडियार कन्नै आट्पडुत्त विमलन इति हि स्तुवन्ति तिरुप्पान आळ्वार महाभागाः आळ्वार महाभागाः वैरिणां विनाशे प्रयुक्तस्य भगवतः दोषः स्यात् अघः स्यात् यतो हि मारणाय सः प्रवर्तते इत्युच्यते चेत् न तेषां वैरित्वमेव सः नाशयति वैरिणं नाशयितुं न इच्छति भगवान् अत एव रावणस्यापि पुनः एकवारं सन्दर्भं दत्तवान् तस्य प्रधानकार्यं भवति भक्तरक्षणम् आद्यम् उद्देश्यं भवति भक्तरक्षणं साधुपरित्राणमेव लक्षणं यदि तत्कर्तुं दुष्कृताः मध्ये विघ्नाः भूत्वा आगच्छन्ति चेत् तेषां विनाशः भवति अस्तु कृष्णः न किमपि उत्तरं दत्तवान् न पिन्नै अपि न किमपि उत्तरं दत्तवती पुनः न पिन्नै देवीमेव उद्बोधयन्ति सेप्पन्न मेन्मुलै सेव्वाय् सिरुमरुङ्गुल् न पिन्नै नङ्गाय् चेप् इति लोहविशेषः वर्तते तस्याः स्तनभागः अत्र वर्ण्यते செப்பென்ன மென்முலை செவ்வாய் சிறுமருங்குல் மிருது ரூபேன வர்த்ததே தஸ்யாஹ ஸ்தனத்வயம் செவ்வாய் சிறுமருங்குல் அதரம் மதுரம் இதிவத் தவ தஸ்யாஹ அதரம் அபி ரக்தமயம் வர்த்ததே அபிச ஸ்மயஹ तदपि बहु शोभनं भासते इति सर्वेपि अवयवाः तस्याः सुन्दराः वर्तन्ते इति भावः तदेव स्वीकृत्य स्तुवन्ति आह्वयन्ति सेप्पन्न मन्मुले सेव्वाय् सिरुमरुङ्गुल् नप्पिन्न नङ्गाय् समस्तसौन्दर्यानाम् आकृतिः त्वं तव आकृतिः समस्त सौन्दर्यानां
समूहः इति नप्पिन्नै नप्पिन्नै नीलादेवी तिरुवे तिरु श्रीहि त्वमेव साक्षात् श्रीहि इति स्तवन समये यदि प्रतिभा वर्तते तर्हि कमपि संबंधं स्वीकृत्य एतादृश स्तुतिं कर्तुं शक्यते। स्तुवन्ति वेदांताचार्याः गोदास्तुत्यां साक्षात् क्षमां करुणया कमलामिव इति। गोदादेवी त्वं तु साक्षात् क्षमा एव, किन्तु तव करुणां तावत् पश्यामश्चेत् त्वं शरीरेव इति अस्माकं भाति। अन्या कमला इव त्वं भासि इति स्तुवन्ति। तद्वत् नीलादेवीमपि त्वमेव श्रीः, अत एव श्रीनिवासः तव भर्ता इति तां च स्तुत्वा तिरुवे तुयिलयाय तुयिलयाय निद्रां त्यज उत्तिष्ठ शय्यां त्यज உக்கமும் தட்டொழியும் தந்து உன் மணாலனை இப்போதே எம்மை நீராட்டியல் ரம்பாவாய். உக்கம் இது ஆலவட்டம் இது உச்சதே, வியஜனம் ஹஸ்தே ஸ்வீகிருத்திய சாமர இது வர்த்ததே கலு பகவத மந்திரேஷு அப்படி திரஷ்டும் சக்கியதே சாமர। चामरः तं च चामरं तेन चामरेण कैङ्कर्यं कर्तुं वयम् इच्छामः। तदर्थम् उक्कं देहि, तट्टोळि इति कन्नाडि इति उच्यते, तट्टोळि दर्शनम् इति उच्यते खलु, तत्सर्वमपि अस्माकं कृते देहि। एतत् सर्वं भगवतः कैङ्कर्यं कर्तुम् अस्माभिः अस्माकम् आवश्यकं भवति। इप्पोदे एम्मै नीराट्टु, कालस्य व्ययः मा भूतु, इदानीमेव एतत्क्षणमेव अस्माकं कृष्णेन सह योजय। नीराट्टु इत्युक्ते कृष्णानुभवं देहि, कृष्णस्य अनुभवम् अस्माकं देहि, अस्मभ्यं देहि इति अर्थः। एवं नप्पिन्नै देवीं प्रार्थयन्ति, सापि प्रसीदति। तद एतदनन्तरं कृष्णस्य उद्बोधनं भवति। अत्र स्वापदेशे एतदेव उच्यते, भगवन्तं प्राप्नोतुं तत्पूर्वं देव्याः देवीनाम् अनुग्रहः अस्माभिः प्राप्तव्यः। श्रीभूनीला इत्यादयः इत्याद्यः देव्यः वर्तन्ते भगवतः। तेषां पुरुषकारं प्राप्य, किमर्थं तेषां पुरुषकारम् इत्युच्यते चेत् अस्माकम् अहङ्कारममकारादयः वर्तन्ते खलु, ते एव विघ्नाः भवन्ति भगवत्प्रापणे, ते एव विरोधिनः बहिः न वर्तन्ते, अस्माकम् अन्तः एव वर्तन्ते। तान् अहङ्कार ममकारादीन् जेतुं न शक्यम् अस्माभिः। अत एव आदौ गुरुं प्राप्य, आचार्यं प्राप्य, तेन द्वारा पुरुषकारप्रपत्तिं देवीनां पुरतः तत्र प्रपत्तिं कृत्वा तदनन्तरं साक्षात् मोक्षस्य कृते प्रपत्तिः कर्तव्यः इति सम्प्रदायः। तदेव सूच्यते अनेन पद्येन। अस्तु, अत्र विरमामि। अनन्तरम् एत्रकलङ्गल् इति एकविंशतितमपद्यस्य अर्थम् अग्रिमध्वनिमुद्रेण वयम् अनुभविष्यामः। महान् धन्यवादः। श्रीमत्यै गोदायै नमः, श्रीमते रामानुजाय नमः, श्रीमते निगमान्तमहादेशिकाय नमः।